विनुकुले जपा कुसुम संकाशम काश्यपेयम महाद्युतिम तमोरिम सर्वपापघ्नम प्रणतोस्मि दिवाकरम विघ्नेश विधिमार्तांड चंद्र इंद्र उपेन्द्र वंदिता नमः गणपते तुभ्यं ब्रह्मणां ब्रह्मणस्पते सदा बाल रूपापि विघ्नात्रिहंत्री महादंती वक्त्रापि पंचास्यमान्या विधीन्द्रादि मृग्या गणेश अभिदामे विधत्तां श्रियं कापि कल्याणमूर्तिः कल्याणमूर्तये नमो नमः महागणपतये नमो नमः कुलदेवताभ्यः ग्रामदेवताभ्यः नगरदेवताभ्यः जगद्गुरुभ्यः नमो नमः अनेककोटि प्रार्थन प्रदक्षिण नमस्कारान् वेदोक्त मंत्रपुष्पांजलिच समर्पयामि यज्ञेन यज्ञमयजन्त देवाः तादृशर्माणि प्रथमान्यादन्न देहनागं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः तत्त्वायामि ब्रह्मणान्तमानस्पदाशास्तेजमानो गर्भिः अहेडमानोर्णेह भोद्दर्शकं समानाय प्रकोशैः ॐ भर्गोस्वरोमस्मात् कुम्भातावाहिताः सर्वा देवताः यथास्थानं यथा सुखं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमः।